today I'm gonna tell Bhagavad Gita and its first chapter. Om Shri Paramatmane Namaha. अथ प्रथमोऽध्यायः अर्जुन विषाद योगः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूदं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्. पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं यूदां द्रुपदपुत्रेण तव शिष्येन धीमता. अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः. दुष्टकेतुस्ते कितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः. युधामन्युश्च विक्रान्तः उक्तमोजास्य वीर्यवान् सौभद्रौ द्रौपदेयश्च सर्व एव महारथाः. अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा. नायका मम सैन्यस्य सन्निधं तान् ब्रवीम्यते. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूराः मदत्ते त्यक्तजीविताः. नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं. पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्. अन्येषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य सञ्जनयन् हर्षं कुरुद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान्. ततः शङ्खाश्च भैर्यश्च पनवानकगोमुखाः सहस्रैवाप्यहन्यन्त सशब्दस्तु मुलोऽभवत्. ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शर्ङ्गो प्रदद्मतुः. काश्यश्च पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः. अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ. काश्यश्च परमेश्वासः शिखण्डीश्च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. द्रुपदो द्रौपदेयाश्च सर्व एव महारथः. द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते. सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्. काश्यश्च परमेश्वर
सघोषो दातराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अतो व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यदि मामप्रतीकारम् अशस्त्रं यावदेतान्निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योष्यमानानवेक्षेऽहं या एतेऽत्र समागताः दातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत कैर्मया सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं निहत्य दातराष्ट्रानः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरूनिति तत्र पश्यति तान् पार्थः पित्रेण पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सहोदरश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गान्धीवं शंसते हस्तात् त्वक्चैव परिदह्यते न च श्रेयोनुपश्यामि भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे गान्धीवं शंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे ओके न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो
गोविन्द किं भोगैर्जीवितेन वा येषामध्ये काङ्क्षितन्नः राज्यं भोगा सुखानि च त इमे वस्थिता युद्धे प्राणां त्यक्त्वा धनानि च. आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वासुराः पौत्राः श्याला सम्बन्धिनस्तथा. एवमुक्त्वा